हरि ओम। सीतामुदारचरितां विदिशां विष्णुर्वन्द्यां त्रिलोकजननीं सितकल्पवल्लीं हेमैरनेकमणिरञ्जितकोटिभागैः भूषाचैरनुदिनं सहितां नमामि। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दुषो जहि। उपस्थिताः समेपि विद्वांसः प्रतिसप्ताहम् इव अस्मिन् सप्ताहे पुनः अहं वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां समेषां पुरतः समुपस्थितोऽस्मि। अवसरे अस्मिन् भवतां समेषां स्वागतम्। अनन्तरं भूमिकां विनैव स्वविषयम् उपस्थापयामि। तत्र भवन्तः जानन्ति यद् गतसप्ताहे ययोः कारिकाद्वयोः व्याख्यानं जातं, तयोः कारिकयोः व्याकरणस्य प्रतिपाद्यः यः विषयः तेषां विषयाणां विवेचनं कृतमस्ति। ते च विषयाः सन्ति यद् शब्दः द्विविधः, अर्थः द्विविधः, सम्बन्धः द्विविधः, द्विविधस्य सम्बन्धस्य फलमपि द्विविधम्। एवम् आहत्य व्याकरणस्य प्रतिपाद्याः अष्टविषयाः भवन्ति। एतेषाम् अष्टानां विषयाणां प्रतिपादनं व्याकरणेन भवति। किन्तु एषां विषयाणां प्रतिपादनं, एषां विषयाणाम् उपस्थापनं व्याकरणेन भवति, तत्र प्रमाणं किमस्ति? यतोहि लक्षणप्रमाणाभ्यां वस्तुसिद्धिः प्रमेयसिद्धिः प्रमाणाद्वा इति सिद्धान्तरीत्या प्रमाणं विना प्रमाणमन्तरेण वा न तावद् वक्तुं शक्नुमः यद् व्याकरणस्य अष्टौ विषयाः प्रतिपाद्याः भवन्ति इति। अतः प्रमाणप्रदानाय प्रमाणविवेचनाय च इयं कारिका लिख्यते आचार्येण यद् ते लिङ्गैश्च स्वशब्दैश्च शास्त्रे यस्मिन् उपदर्शिताः स्मृत्यर्थम् अनुगम्यन्ते केचिदेव यथागमम्। कारिकायाः अन्वयः वर्तते यद् ते अस्मिन् शास्त्रे लिङ्गैश्च स्वशब्दैश्च उपदर्शिताः स्मृत्यर्थं यथागमं केचिदेव अनुगम्यन्ते इति कारिकायाः अन्वयः वर्तते। तत्र अन्वयप्रसङ्गे सर्वप्रथमं वाक्यमागतं ते अस्मिन् शास्त्रे। तत्र ते इति शब्दः सर्वनामशब्दः। सर्वनामशब्दः पूर्वपरामर्शकाः भवन्ति इति सिद्धान्तः प्रचलितः। अयं सिद्धान्तः यद् बुद्धिविशेषविषयतावच्छेदकत्वोपलक्षित तत्तद्धर्मावच्छिन्नस्य बोधकाः सर्वनामशब्दाः भवन्ति इति। अतः ते पदेन पूर्वस्मिन् प्रतिपादिताः ये विषयाः अष्टविषयाः तेषां विषयाणामेव ते पदेन ग्रहणम् अस्माभिः क्रियते। ते च विषयाः अष्टौ भवन्ति, ते च विषयाः अष्टौ सन्ति। यथा अहम् उक्तवान् अस्मि यद् शब्दः द्विविधः, अर्थः द्विविधः, शब्दार्थयोः सम्बन्धः द्विविधः, द्विविधस्य सम्बन्धस्य फलं द्विविधम् इति आहत्य अष्टौ विषयाः प्रतिपाद्यविषयाः व्याकरणस्य भवन्ति। तेषामेव विषयाणां ग्रहणं ते पदेन भवति अस्मिन् शास्त्रे व्याकरणशास्त्रे।
लिंगैः लिंगैश्च अर्थात प्रमाणेन प्रमाणैः वा अथ च स्वशब्दैश्च उपदर्शिताः स्वशब्दैः अर्थात साक्षात् बोधक शब्दैः उपदर्शिताः कथिताः प्रतिपादिताः अतः उपदर्शिताः ये विषयाः तेषामेव स्मृत्यर्थं साधु तदपदर्थ स्मरणार्थम् उपदर्शिताः ये अष्टौ विषयाः ते विषयाः एव साधु पद तद स्मरणार्थं मन्वादि स्मृति निबंधार्थं वा यथा आगमम् अर्थात प्रातिसाख्यादि कास कृष्णादि पूर्व व्याकरण श्रुति स्मृति अनुसारम केचिदेव अनुगम्यन्ते स्वीक्रियन्ते न तो सर्वे केचिदेव अर्थात के सन्ति ते तो आपोद्धार पदार्थ रूपाः अन्वाख्ये शब्द रूपाश्च अनुगम्यन्ते स्थालीपुलाकन्यायेन अनुगम्यन्ते स्वीक्रियन्ते इति। एवं रीत्या अस्यां कारिकायां पूर्वोक्ताः ये विषयाः तेषां विषयाणां मात्र संकीर्तनं जातं। तत्र प्रमाणं किमस्ति इति प्रमाणं न विवेचितं। प्रमाणं किमस्ति इति प्रमाणं न वर्तते अस्यां कारिकायां, किन्तु मात्र शब्देन संकीर्तनमेव जातं। नाम मात्रेण वस्तु संकीर्तनं जातम्। अतः अवश्यमेव प्रमाणं वक्तव्यम्, अवश्यमेव प्रमाणं दातव्यं यद् ये अष्टौ विषयाः तेषां विषयाणां पक्षे किं प्रमाणमस्ति, किं प्रमाणम् आश्रित्य भर्तृहरिः इमे विषयाः प्रतिपादिताः। तत्र एषु विषयेषु सर्वप्रथमं विषयः आगतः आपोद्धार पदार्थः इति। आपोद्धार शब्दस्य मया अर्थः कृतः यद् प्रकृति प्रत्यय विभागः इति। प्रकृति प्रत्यय विभागेन तदर्थ विभागेन वा प्रकृति प्रत्यय विशिष्टः यः समुदायः तत्समुदायजन्यः यः अर्थः तस्य अर्थस्य ज्ञानं भवति। अर्थात प्रकृति प्रत्यय विशिष्टः यः समुदायः यथा पाचयति इति। पाचयति इत्यत्र प्रकृतिः अपि वर्तते, प्रत्ययः अपि वर्तते, किन्तु कः प्रकृत्यंशः कः प्रत्ययांशः कः इति न ज्ञातमस्ति। इदानीं पाचयति इति क्रियावाचक शब्दोच्चारणानन्तरं न ज्ञायते यद् कः प्रकृत्यंशः कश्च प्रत्ययांशः, प्रकृत्यर्थः कः प्रत्ययार्थः कः, उभयोः सम्मिल्य कः अर्थः भवति इति नस्माभिर्ज्ञायते। एवं रीत्या पचति इति प्रकृति प्रत्यय विशिष्ट समुदायस्य यः अर्थः तदर्थ ज्ञानाय एव आपोद्धारः क्रियते। अर्थात प्रकृति प्रत्ययानां विभागः क्रियते। तत्र इदं तु सत्यं, परञ्च प्रकृति प्रत्यय विभागः भवति। प्रकृति प्रत्यय विभागेन प्रकृति प्रत्यय विशिष्ट समुदायस्य अर्थः ज्ञातव्यः इत्यत्र किं विनिगमकम्, किम् अयं सिद्धान्तः भाष्यकारेण स्वीकृतः, किं भाष्यकारेण अयम् उपायः कल्पितः यद् प्रकृति प्रत्यय विशिष्ट समुदायजन्यः यः अर्थः तदर्थस्य ज्ञानं प्रकृति प्रत्यय विभागेन तदर्थ विभागेन वा ज्ञातव्यः। यदि
भाष्ये प्रकृति प्रत्यय विभाग द्वारा अर्थ ज्ञान से या प्रणाली सा प्रणाली वर्णिता अस्ति चेत सा प्रणाली आश्रिता अस्ति चेत तदा तु प्रकृति प्रत्यय विभागेन तद विशिष्ट समुदायस्य अर्थः ज्ञातव्यः। अतः आपोद्धारे ही इदमपि सत्यं यद शास्त्र व्यवहाराय शास्त्रीय प्रक्रियायाः निर्वाहाय एव आपोद्धारः क्रियते। यदि शास्त्रीय प्रक्रियायाः काचित् उपयोगिता न भवति चेत् तदा आपोद्धार पदार्थः व्यर्थः। एवं रीत्या इदं तु सत्यं यद शास्त्र व्यवहारार्थम एव शास्त्रीय प्रक्रिया निर्वाहाय एव आपोद्धारः अर्थात् प्रकृति प्रत्यय विभागः कर्तव्यः भवति। एवं रीत्या अयं सिद्धान्तः कुत्र आगतः यं सिद्धान्तम् आदाय परवर्तिभिः आचार्यैः अस्य पक्षस्य आपोद्धार पक्षस्य प्रतिपादनं कृतम्। अस्मिन् विषये प्रमाणं दातव्यं तदैव लिङ्गैश्च लिङ्गैः अर्थात् प्रमाणैः। किन्तु प्रमाणं किमस्ति? यदि ते लिङ्गैश्च इत्युक्तं चेत् तर्हि लिङ्गं प्रमाणं। तत्र किं प्रमाणं? तत्र प्रमाणत्रयं वर्तते। अत्र व्याकरणे प्रकृतिप्रत्यय विभागः स्वीकर्तव्यः भवति। प्रकृतिप्रत्यय विभागेन तदर्थ विभागेन वा समुदायार्थः ज्ञातव्यः। अयं सिद्धान्तः भगवता भाष्यकारेण सूत्रत्रये उपपादितम्। तत्र एकं सूत्रमस्ति हेतुमति चैति सूत्रं, द्वितीयं सूत्रमस्ति स्त्रियामिति सूत्रं, तृतीयं सूत्रमस्ति नयः इति सूत्रम्। सूत्रत्रयेपि एकः एव विषयः प्रतिपादितः। सूत्रत्रयेण एकमेव प्रमाणमागच्छति यद् व्याकरणे प्रकृतिप्रत्यय विभागः स्वीकर्तव्यः शास्त्रीय प्रक्रिया निर्वाहाय अथ च समुदायार्थज्ञानाय अवश्यमेव प्रकृतिप्रत्यय विभागः स्वीकर्तव्यः इति। तत्र एकं सूत्रमादाय अहं वच्मि यद् कः प्रसङ्गः कः अस्ति हेतुमति चैति सूत्रस्य येन प्रसङ्गेन इदं ज्ञायते यद् प्रकृतिप्रत्यय विभागस्य समर्थनं कृतं भगवता भाष्यकारेण इति। तत्र विचारः अयं वर्तते इति यद् पाचयति इति समुदाये सत्यं धातु अवधिकः णिच प्रत्ययः पाचयति इति समुदाये पाचयति इति प्रकृति प्रत्ययार्थ समुदाये प्रकृति प्रत्यय विशिष्ट समुदाये अवधिभूतः धातुः अथ च धातुमुद्दिश्य णिच प्रत्ययः जातः। किन्तु तस्य णिच प्रत्ययस्य अर्थः कः इति तत्र विचारः। एकेन उक्तं यः ऋत्विग आचार्यः ऋत्विगाचार्येण उक्तं यद् णिच प्रत्ययार्थः प्रवर्तना णिच प्रत्ययार्थः अध्येषणं णिच प्रत्ययार्थः प्रार्थना इति। एवं रीत्या अन्येन उक्तं यद् णिच प्रत्ययार्थः मात्र प्रेषणे अध्येषणे अनुमतौ उपदेशे च अनुग्रहात्मकः यः व्यापारः सः व्यापारः णिच प्रत्ययस्य वाच्यः। एवं भूतः विचारः हेतुमति चैति सूत्रे णिच प्रत्ययार्थः कः भवितुमर्हति? धातु अवधिक विधीयमानः यः णिच प्रत्ययः तस्य णिच प्रत्ययस्य
अर्थः कः? ऋत्विगाचार्याणां मते भिन्नः अर्थः, आचार्य पाणिनि मते भिन्नः अर्थः। एवं तत्र सिद्धान्तः कः? तत्र भगवता भाष्यकारेण पाणिनि प्रोक्तः यः सिद्धान्तः यद् प्रेषणः प्रेषणे रूपे अर्थे एव अथवा आज्ञा अर्थे एव णिच् प्रत्ययस्य प्रयोगः भवति, अनुमति अर्थे वा णिच् प्रत्ययस्य प्रयोगः भवति इति सिद्धान्तः सिद्धान्तितः। एवं सति यदि पाचयति इति समुदाये प्रकृति प्रत्यय विभागः भवत्येव नहीं, अथवा पाचयति इति समुदाये यदि प्रकृति प्रत्ययस्य विभागः न स्वीक्रियते तदा णिच् प्रत्ययार्थः ऋत्विगादि आचार्याणां मते एतदर्थकः, आचार्य पाणिनि मते एतदर्थकः इति विचारपरकः यः भाष्यग्रन्थः तस्य भाष्यग्रन्थस्य असंगत्यापत्तिः। एवं रीत्या हेतुमति च इति सूत्र भाष्य प्रामाण्यात्, हेतुमति च इति सूत्रे णिच् प्रत्ययार्थ प्रदर्शन णिच् प्रत्ययार्थ निर्णायक परभाष्य व्याख्यानात् अवश्यमेव अयं सिद्धान्तः स्वीक्रियते यद् व्याकरणे प्रकृति प्रत्ययोः विभागः स्वीकृतः भवति शास्त्रीय प्रक्रिया निर्वाहाय। एवं रीत्या शब्दस्य द्वैविध्यम् आगतम्, शब्दस्य द्वैविध्यम् आगतम्। पच धातु अवधिकः णिच् प्रत्ययः इति। तो पच प्लस णिच् इति या अवस्था, सा अवस्था अन्वाख्येय शब्दस्य वर्तते, सा संज्ञा अन्वाख्येय शब्दस्य वर्तते। किंतु पाचयति इति शब्दस्य या अवस्था प्रकृति प्रत्यय विशिष्टेन निष्पन्नः यः क्रियावाचकः शब्दः पाचयति इति तस्य अवस्था स्थिति रूपस्य स्थिति लक्षणस्य वर्तते। यतोहि स्थिति लक्षणं ज्ञापकं लक्षणं स्वरूपं। स्थिति लक्षणम् इत्यत्र लक्षण शब्दः स्वरूपपरः। एवं रीत्या स्थिति लक्षणम् अर्थात स्थिति स्वरूपस्य बोधकं। स्थितिः का अस्ति? यत्र परिवर्तनं न भवति, यत्र नास्ति परिवर्तनं संभवति, परिवर्तनं न संभवति, तदेव स्थितिः, सा एव स्थितिः। तादृश अपवर्तनीयायाः स्थितेः ज्ञापकः शब्दः पाचयति इति कृत्वा स्थितिलक्षणः शब्दः पाचयति। अथ च अन्वाख्येयः शब्दः पच णिच् तिङ् इत्यादि प्रकृति प्रत्यय विभागः। अयं सर्वोऽपि विषयः हेतुमति च इति सूत्रे आगतः। अर्थात निजर्थ निर्णायकः यः प्रसंगः तेन प्रसंगेन इदं ध्वनितम्। एवं रीत्या आपोद्धार विषये प्रमाणं वर्तते हेतुमति च इदं सूत्रम्। अग्रे आगतं यद् स्थितिलक्षणपदेन पदस्य ग्रहणं पदार्थः वाक्यार्थो वा तथा हि उक्तं। नहि वा पदस्यार्थे प्रयोगात्, इदं वार्तिकमस्ति। नहि वा पदस्यार्थे प्रयोगात् पदार्थस्य वाक्यार्थस्य च स्थितिलक्षणार्थस्य रूपे स्वीकृतः वर्तते। उक्तं तत्र नहि किंचित् पदं नाम रूपेण नियतं क्वचित्
पदानां रूपमर्थो वा वाक्यार्थादेव जायते। एवं रीत्या न न वा पदस्यार्थे प्रयोगात् न वा पदस्यार्थे प्रयोगात् इदं यद्वार्तिकं वर्तते तद्वार्तिकमेव स्थितिलक्षणे पदे अथ च वाक्यार्थे प्रमाणम्। अतः स्थितिलक्षण विषयकं प्रमाणम् इदं वार्तिकरूपानुशासनमेव अस्ति। एतदनन्तरं सम्बन्धः एतदनन्तरं कः आगच्छति? सम्बन्धः। तो सम्बन्धः अथ च मध्ये एकः अन्यः अपि विषयः यद् अन्वाख्येयः। अन्वाख्येयस्य विषये अहम् उक्तवान् अस्मि। यदि पदस्य अन्वाख्यानं भवति वाक्यस्य वा अन्वाख्यानं भवति। कथितं वर्तते तत्र अर्थात् पदं साविधेयं पदात् वाक्यार्थनिर्णयः। अर्थात् पदं साविधेयं पदात् वाक्यार्थनिर्णयः पदसंघातजं वाक्यं वर्णसंघातजं पदम्। तो साविधेयं पदं पदात् वाक्यार्थनिर्णयः। वाक्यार्थनिर्णये पदार्थज्ञानं कारणं। तर्हि पदं किमस्ति? पदसंघातजं वाक्यं वर्णसंघातजं पदं। वर्णसमुदायः पदं पदानां समुदायः वाक्यं पदानां समूहो वाक्यं वर्णानां समूहो पदमिति। तत्रैव कारिका वर्तते। पदम् अर्थात् पदं साविधेयं पदात् वाक्यार्थनिर्णयः पदसंघातजं वाक्यं वर्णसंघातजं पदमिति। अनेन रीत्या अन्वाख्येयं पदमपि भवति अन्वाख्येयं वाक्यमपि भवति। अथ च पदार्थस्यापि निर्णयः वाक्यार्थस्यापि निर्णयः। एवमेव सम्बन्धविषये आगच्छति। यद् सम्बन्धविषये किं प्रमाणमस्ति? तत्र उक्तं यदा कार्यकारणभावेन योग्यभावेन च स्थितः सम्बन्धः द्विविधः उक्तः। एकः सम्बन्धः कार्यकारणभावः, अपरः सम्बन्धः योग्यतारूपः। कार्यकारणभावरूपस्य सम्बन्धस्य चर्चा कुत्र वर्तते? तत्रापि तस्यापि चर्चा कृता वर्तते यद् तेऽपि हि तेषाम् उत्पत्तिः प्रभृत्यादि विनाशात् बुद्धिर्व्याचक्षाणाः सतो बुद्धिः विषयान् प्रकाशयन्तीति। इदं यद् वाक्यं वर्तते भाष्यस्य इदं वाक्यमेव प्रमाणं यद् शब्दार्थमध्ये कार्यकारणभावः सम्बन्धः भवति। स्वरूपं तस्य किं भविष्यति इति अन्या कथा। एवमेव योग्यभावरूपः योग्यभावेनापि यः सम्बन्धः उपवर्णितः तत्रापि उक्तम् अविधानं पुनः स्वाभाविकम्। अविधानं पुनः स्वाभाविकमिति। तो तत्र अविधानं पुनः स्वाभाविकम्। अविधानं कथनम् अर्थात् अर्थः स्वाभाविकमिति। तो स्वाभाविकं यतोहि योग्यतायाः वर्णनं स्वाभाविकसम्बन्धरूपेणैव कृतं वर्तते। इन्द्रियाणां स्वविषयेषु अनादिर्योग्यता यथा अनादि अर्थैः शब्दानां सम्बन्धः योग्यता तथा अस्यां कारिकायां योग्यतारूपस्य सम्बन्धस्य यद् वर्णनं कृतं तत्तु स्वाभाविकसम्बन्धस्यैव वर्णनं कृतं वर्तते। अस्य स्वाभाविकसम्बन्धस्य चर्चा पाणिनीयसूत्रे द्वितीयाध्यायस्य द्वितीयपादस्य यः 98 सूत्रं वर्तते तस्मिन् सूत्रे कथितम् अविधानं पुनः स्वाभाविकम्। वार्तिकं वर्तते
इदं तस्य सूत्रस्येदं वार्तिकं यद अविधानं पुनः स्वाभाविकम् इति। तो अविधानं पुनः स्वाभाविकम् इदं यदवार्तिकमस्ति तदवार्तिकं योग्यतारूपः स्वाभाविकः सम्बन्धः शब्दार्थयोः मध्ये भवति इत्यस्य वर्णनं जातम्। अतः इदं वार्तिकरूपानुशासनमेव प्रमाणमस्ति यद् व्याकरणे शब्दार्थयोः मध्ये स्वाभाविकः सम्बन्धः। अथ च द्विविधः यः सम्बन्धः तस्य सम्बन्धस्य फलम् अपि द्विविधं प्रतिपादितं। तत्र तु पस्पशाह्निके महाभाष्ये एव वर्णितः पस्पशाह्निके महाभाष्ये एव प्रतिपादितमस्ति यद् साधुशब्दप्रयोगे धर्मः समानायामर्थावगतौ शब्दैश्च अपशब्दैश्च तत्र साधुशब्दप्रयोगे धर्मः इति। नापभासित वै नापम्लेक्षित वै इति। तत्र समानायाम अर्थावगतौ शब्दैश्च अपशब्दैश्च इति तत्र शास्त्रेण धर्मनियमः क्रियते इत्यनेन साधुशब्दस्य साधुशब्देन सह यः तज्जन्य अर्थस्य सम्बन्धः तत्र अविधायकत्वं वर्तते। अर्थात शब्दे शक्तिद्वयम् एकम एका च शक्तिः अविधान रूपा अर्थबोध जनकता रूपा द्वितीया च अदृष्टोत्पादकता रूपा। तत्र असाधु शब्देन सह यः सम्बन्धः सह तेन सम्बन्धेन मात्र अर्थबोधः एव भवति, पुण्यजनकता तत्र न वर्तते। किन्तु साधु शब्देन सह यः सम्बन्धः तेन सम्बन्धेन अर्थबोधः अपि भवति, अथ च तत्प्रयोगे पुण्यजनकता अपि भवति। एवं रीत्या इमानि एव प्रमाणानि सन्ति यैः प्रमाणैः भर्तृहरिः अष्टानां विषयाणां प्रतिपादनं कृतवान्। इमानि एव प्रमाणानि सन्ति। एवं रीत्या स्मृत्यर्थं केचिदेव स्मृत्यर्थम् अनुगम्यन्ते। अर्थात कश्चन सिद्धान्तः प्रातिशाख्ये वर्तते, कश्चन सिद्धान्तः अन्यत्र कुत्रापि वर्तते, कश्चन सिद्धान्तः स्मृतिषु वर्तते, स्मृतिषु प्रतिपादितः वर्तते। तत्र केचनेव यथागमम् येषां सिद्धान्तानाम् उपयोगितास्ति तस्यैव सिद्धान्तस्य स्मरणं कृतं। विचार्यतां चिन्तयन्तु यद् स्मरणं कस्य भवति। बहुधा मया उक्तं यद् स्मरणविषये लक्षणत्रयं समुपस्थितं भवति। तत्र एकं लक्षणमस्ति संस्कारमात्रजन्यं ज्ञानं स्मृतिः। ज्ञातविषयं ज्ञानं स्मृतिः इति तर्कभाषायाम् उक्तं। योगसूत्रे उक्तं अनुभूतविषयस्यासंप्रोषा स्मृतिः इति। लक्षणं किमपि स्यात्, किन्तु इदं तु सत्यं यद् यः विषयः पूर्वतः ज्ञातः वर्तते सर्वदा तस्यैव विषयस्य स्मरणं भवति। यः विषयः न हि पूर्वतः ज्ञातः तस्य विषयस्य स्मरणं कदापि न भवितुमर्हति। एवं रीत्या अष्टौ ये विषयाः स्मृताः सन्ति, ये अष्टौ विषयाः सन्ति, ये स्मृताः सन्ति पाणिनीयव्याकरणे, ते विषयाः इतः पूर्वमपि वर्णिताः सन्ति। तेषां विषयाणां ज्ञानं पूर्वतः अस्ति। तत्तद् स्मृतिषु प्रातिशाख्यादिषु च
अयं विषयः प्रतिपादितः वर्तते। तमेव तं विषयमेव आदाय अस्मिन् शास्त्रोपयोगी तेषां विषयाणां प्रतिपादनं क्रियते। यथा भवन्तः जानन्ति एव यद् वर्णानां या उच्चारण प्रक्रिया वर्तते, वर्णानां यदस्थानमस्ति, वर्णानां च यः प्रयत्नः अस्ति, सः तदस्थानं स च प्रयत्नः पाणिनीयशिक्षायां प्रतिपादितमस्ति। पाणिनीयशिक्षायां तेषां वर्णनं वर्तते। तद्वदेव बहुव्रीच प्रातिशाख्येऽपि कस्य वर्णस्य किमुच्चारणं स्थानं, कस्य वर्णस्य कः प्रयत्नः इति बहुव्रीच प्रातिशाख्येऽपि प्रतिपादितम्। तत्र बहुव्रीच प्रातिशाख्ये यत् प्रतिपादितम् अस्ति तदेवमस्ति यद् पाणिनीयव्याकरणरीत्या या पाणिनीयशिक्षारीत्या एकारस्य कंठतालुस्थानं भवति। एकारे कंठतालुजनकता पाणिनीयशिक्षारीत्या, किन्तु बहुव्रीच प्रातिशाख्यरीत्या एकारः एकारे न हि कंठतालुस्थानजनकता किन्तु मात्र तालुस्थानजनकता। यदा चिन्तयन्तु, यदा एकारस्य कंठतालुस्थानमस्ति तत्पक्षे सकारस्य तालव्यसकारस्य एकारेण सह सवर्णसंज्ञा न भवति। आभ्यन्तरप्रयत्नश्चतुर्धा इति पक्षे सकारस्य एकारेण सह सवर्णसंज्ञा न भवति। यतोहि सकारे तालुस्थानजन्यता एकारे च कंठतालुस्थानजन्यता वर्तते इति यावत् उच्चारणस्थानसाम्याभावात् उभयोः सवर्णसंज्ञा न भवति। किन्तु यदि बहुव्रीच प्रातिशाख्यरीत्या प्रतिपादनं क्रियते तदा बहुव्रीच प्रातिशाख्यरीत्या एकारः अपि मात्र तालुस्थानजन्यं वर्तते। एकारेपि मात्र तालुस्थानजन्यता। यदा एकारे मात्र तालुस्थानजन्यता तदा तालव्यसकारेण सह एकारस्य सवर्णसंज्ञा भविष्यति चतुर्धा आभ्यन्तरप्रयत्नपक्षे। किन्तु पाणिनीयशिक्षायां यत् प्रतिपादितं यद् कंठतालुस्थानम् एकारस्य तत्तु स्वीकृतं, किन्तु बहुव्रीच प्रातिशाख्ये यत् प्रतिपादितमस्ति मात्र तालुस्थानजन्यत्वम् एकारे तच्च न स्वीकृतं। यतोहि सः पाणिनीय शास्त्र प्रक्रिया उपयोगी नास्ति। तत्र पाणिनीय व्याकरण शास्त्रीया या प्रक्रिया तदुपयोगित्वं नास्ति बहुव्रीच प्रातिशाख्ये यत् प्रतिपादितम्। अतः तस्य स्वीकरणं न भवति। तदेव कथयति केचिद् एव अनुगम्यन्ते, सर्वे सिद्धान्ताः न स्वीक्रियन्ते। ये सिद्धान्ताः तत्तद् स्मृतिषु तत्तद् प्रातिशाख्येषु वा प्रतिपादिताः सन्ति, ते सर्वे सिद्धान्ताः न अस्माभिः स्वीक्रियते। ते एव सिद्धान्तः स्वीक्रियते यैः सिद्धान्तैः पाणिनीय व्याकरण शास्त्रीय प्रक्रियायाः निर्वाहः भवति। ये सिद्धान्ताः पाणिनीय व्याकरण शास्त्रीय प्रक्रियायाः प्रतिबन्धकाः न भवन्ति। ये च प्रतिबन्धकाः न हि तेषां सिद्धान्तानाम् अस्मिन् शास्त्रे स्वीकृतिः भवति या तेषां सिद्धान्तानां ग्रहणं भवति अस्मिन् शास्त्रे। तदेव तद्ध्वनयितुमेव उक्तं कारिकायां
केचिद एव अनुगम्यन्ते स्मृत्यर्थम स्मृत केचिदेव यथागमम यथाशास्त्रम केचनैव सिद्धान्ताः स्वीकृताः भवन्ति। ये सिद्धान्ताः प्रक्रियायाः प्रतिबन्धकाः न सन्ति, प्रक्रियायाः सम्पोषकाः सन्ति, तेषामेव सिद्धान्तानां ग्रहणं भवति। तदेव प्रतिपादितं वर्तते अस्यां कारिकायाम्। अस्याः कारिकायाः इदमेव तात्पर्यं वर्तते इति। अग्रिमा च कारिका वर्तते यद् शिष्टेभ्यः आगमात् सिद्धाः साधवः धर्मसाधनम् अर्थप्रत्यायनाभेदे विपरीतस्तु असाधवः। ततः पूर्वमुक्तं संबंधाः साधु असाधुषु। तो संबंधाः साधु असाधुषु इत्युक्त्या साधूनाम् असाधूनाञ्च बोधकत्वाविशेषः यथा बोधकता व्याकरणनये अन्येषां नये भिन्ना कथा वर्तते, अहं कथयिष्यामि। किन्तु व्याकरणनये यथा बोधकता यथा अर्थ प्रत्यायकता साधु शब्देषु साधु शब्दनिष्ठा तथा अर्थ प्रत्यायकता अर्थबोधकता असाधु शब्दनिष्ठापि। एवं रीत्या संबंधः अर्थस्य शब्देन सह संबंधः समान रूपेण साधौ असाधौ च वर्तते। किंतु तत्र भेदः कः भेदः? यदि समान रूपेण अर्थ प्रत्यायकता साधु शब्दवत् असाधु शब्देपि तदा कः भेदः? किं वैलक्षण्यं? तत्र वैलक्षण्यमस्ति यदा साधु शब्दस्य प्रयोगः क्रियते तदा अर्थ प्रत्यायकतया सह धर्मः अपि भवति, अदृष्टस्योत्पत्तिरपि भवति। असाधु शब्दस्य यदा प्रयोगः क्रियते तदा अर्थबोधः तु जायते, अर्थबोधे न काचित् विप्रतिपत्तिः, परञ्च धर्मोत्पत्तिर्न भवति, अदृष्टोत्पादकता नास्ति। असाधु शब्दे अर्थबोधकता तु वर्तते, किन्तु अदृष्टोत्पादकता नास्ति। साधु शब्दे अर्थबोधकता सह अर्थबोधकत्वेन सह अदृष्टोत्पादकत्वमपि वर्तते। एवं रीत्या साधु शब्दानामेव प्रयोगः कर्तव्यः। तत्र कः शब्दः साधुः कश्च शब्दः असाधुः इति अवश्यमेव निर्णयः कर्तव्यः भवति। यदा अयं सिद्धान्तः सिद्धान्तितो भवति यद् साधु शब्देभ्यः एव साधु शब्देषु यथा अर्थ प्रत्यायकता शक्तिः वर्तते तथैव अर्थ प्रत्यायकता शक्तिः यदि असाधु शब्देपि वर्तते, किन्तु अदृष्टोत्पादकता साधु शब्दे एव असाधु शब्दे नास्ति चेत् तदा अवश्यमेव अयं विषयः विचारणीयः भवति, अवश्यमेव अयं विषयः मनसि आगच्छति। तर्हि यद् कः शब्दः साधुः अथ च यस्य शब्दस्य यः शब्दः साधुः इति स्वीक्रियते, यस्मिन् शब्दे साधुत्वं तिष्ठति, अथवा साधु शब्दस्य निर्णयः कथं भवति, कथं निर्णयः कर्तव्यः? यद् अयं शब्दः साधुः अयं च शब्दः असाधुरिति, तदेव निर्णयाय तस्य विषयस्यैव प्रतिपादनाय कथयति यद् शिष्टेभ्यः
आगमात् सिद्धाः साधवः धर्म साधनम अर्थ प्रत्यायना भेदे विपरीतस्तु असाधवः। तत्र अर्थ प्रत्यायना भेदे अर्थ प्रत्यायनस्य अर्थात अर्थबोधकत्वस्य साधूनां असाधूनांच विशेषाभावेपि समाने सत्यपि शिष्टेभ्यः आगमात् सिद्धाः शब्दाः साधवः इति। तत्र शिष्टेभ्यः शिष्टः कः भवति? यतोहि इदानीन्तनकालस्य इयं स्थितिः यद् कश्चनपि जनः स्वकृते अशिष्टत्वं न स्वीकरोति, सर्वोऽपि जनः स्वस्य कृते स्वात्मानं शिष्टं मन्यते, अतः अवश्यमेव शिष्टस्य परिभाषा स्वीकरणीया। तर्हि शिष्टत्वं नामत्र आप्तोपदेशः। यः आप्तः सः एव वस्तुतः शिष्टः। तो आप्तः कः भवति? यद् रागादि वसादपि यः नान्यथावादी सः वस्तुतः भवति आप्तः। तो रागादि वसादपि यः नान्यथावादी सः एव वस्तुतः आप्तः इति। तेन आप्तेन उच्चरितः यः शब्दः सः शब्दः साधु भवति इति साधुत्वस्य एकं कारणम्। यतोहि एवं नास्ति यद् केनचित् व्याकरणेन यदि शब्दस्य साधुता न संभवति चेत् सः शब्दः असाधुरेव, एवं न स्वीकुर्मः। किन्तु यदि सः शब्दः आप्तपुरुषेण उच्चरितः, तस्मिन् शब्दे आप्तोच्चरितत्वं वर्तते चेत् तस्मिन् शब्देपि साधुत्वं स्वीकर्तव्यम्। एकं कारणम् उक्तं शिष्टेभ्यः आगमात्। शिष्टेभ्यः सिद्धाः न शिष्टेभ्यः उच्चरिताः या शिष्टोच्चरिताः शब्दाः साधवः भवन्ति। अथ च आगमात्। आगमात् इत्यस्य तात्पर्यमस्ति अनाद्यवच्छिन्न आचार परंपरा स्मृति रूपात्। अनादिकालतः प्रचाल्यमाना या परंपरा, अनादिकालात् या परंपरा आगच्छति, तस्याः परंपरायाः स्मरणमेव स्मृतिरूपः एव आगमः। यतोहि आगमस्य स्मरणं भवति। आगमस्य किं भवति? आगमस्य स्मर्ताः ऋषयः सन्त्येव इति। एवं रीत्या तो अनाद्यनवच्छिन्न आचार परंपरा या वर्तते सः एव वस्तुतः आगमः। तो कास्ति अनादि परंपरा, अनाद्यनवच्छिन्न परंपरा? तो भवद्भिः एका सुदीर्घा परंपरा श्रूयते यद् बृहस्पतिः इंद्राय, इंद्रश्च भारद्वाजाय, भारद्वाजः ऋषिभ्यः, ऋषिः ऋषयः ब्राह्मणेभ्यः इति एका सुदीर्घा परंपरा वर्तते। बृहस्पतिः इंद्राय प्रोवाच, इंद्रः भारद्वाजाय प्रोवाच। इयं स्मृतिः पूर्वं श्रवणे एव आसीत्, लिपिरूपा नासीत्। अनन्तरं लिपिरूपता आगता अस्यां स्मृतौ। एवं रीत्या इयमेका सुदीर्घा परंपरा यद् ब्रह्मणः
ब्रह्मणः इंद्राय अध्यापित इंद्राय प्रोवाच इत्यादि रीत्या एक परंपरा इति बहुधा श्रुतमेव। किंतु तस्यां परंपरायां कश्चन क्लेशः आसीत्। तम क्लेशं मनसि निधाय परवर्तिनः आचार्याः कासकृष्णादयः, पाणिनेः पूर्वं ये आचार्याः कासकृष्णादयः, ते आचार्याः तस्यां परंपरायां दोषं दृष्ट्वा एका स्मृतिः रचिता। किंतु अनन्तरं पाणिनिः अल्पे एव काले महतां साधु शब्दानां ज्ञानं यथा रीत्या स्यात् एतदर्थं व्याकरणशास्त्रस्य रचना कृता इति। एवं सति आगमात् इति आगमपदेन आगमात् सिद्धः साधवः धर्म साधनम् स्वयमेव कथयति यद् साधवः शब्दः साधवः ये शब्दाः तेषु शब्देषु धर्म साधनत्वं विद्यते। कारणमिदमस्ति यद् अर्थबोधकता समान रूपेण वर्तते। अतः अर्थबोधकत्वेन साधु असाधु शब्दयोर्मध्ये भेदः नास्ति। अर्थबोधकत्वेन साधु असाधु शब्दयोर्मध्ये भेदः न प्रतिपादयितुं शक्यते। अतः येन धर्मेण अथवा यः धर्मः उभयोः भेद प्रतिपादकः तस्यैव धर्मस्यत्र उपादानं कृतम्। तदेव कथयति प्रत्यायन अभेदे प्रत्यायनं ज्ञानम्। अर्थ प्रत्यायनम अर्थात अर्थ प्रत्यायकता अर्थबोधकता अभेदे अस्ति, विशेषः नास्ति, भेदः नास्ति। किन्तु यः ये शब्दाः असाधवः सन्ति येषां प्रयोगः न शिष्टैः कृतः न वा व्याकरणेन तेषां शब्दानां संस्कारः एवं भूताः ये शब्दाः ते शब्दाः भवन्ति असाधवः। एतद् विषये अहं किञ्चित् वच्मि यद् शब्दानां यद् साधुत्वम् असाधुत्वं वा भवति कश्चन शब्दः स्वरूपतः एव असाधु, कश्चन शब्दः स्वरूपतः एव साधु। यतोहि यः शब्दः व्याकरणे या यस्य शब्दस्य व्याकरणेन संस्कारः जातः, यः शब्दः व्याकरणेन संस्कारितः सः शब्दः साधुः भवति। किन्तु यस्य शब्दस्य व्याकरणेन संस्कारः न जातः सः शब्दः वस्तुतः असाधुः भवति। इदं तु सत्यमस्ति। परञ्च असाधुता कस्मिंश्चित् शब्दे असाधुत्वं वा स्वरूपतः तिष्ठति। अर्थात् कश्चन शब्दः स्वरूपतः असाधुः भवति यत्र व्याकरण संस्कारस्य चर्चैव नास्ति। यथा आणवयति वट्टयति इति। आणवयति इत्यस्य अर्थः आज्ञापयति, वट्टयति इत्यस्य अर्थः वर्तयति इति। तो आणवयति वट्टयति अनयोः शब्दयोः स्वरूपतः एव असाधुत्वं, यतोहि न हि एतेषां व्याकरणेन संस्कारः जातः। अतः एषु शब्देषु स्वरूपतः असाधुत्वं तिष्ठति। परञ्च चिन्तयन्तु यदा पस्पशाह्निके महाभाष्ये गोशब्दस्य के अपभ्रंशाः भवितुमर्हन्ति इति यदा परिगणनं कृतं भगवता भाष्यकारेण तदा उक्तं गावी गोणी गोता गोपतलिका इति। एकस्य शब्दस्य बहवः अपशब्दाः, एकस्य शब्दस्य बहवः अपभ्रंशाः
यथा गावी गोणी गोता गोपतलिका इति। एषु शब्देषु एकोऽपि शब्दः तथा भूतः नास्ति यस्य संस्कारः व्याकरणेन न भवति। गावी गोणी गोता गोपतलिका एषु गो शब्दस्य अपभ्रंशेषु परिगणिताः ये शब्दाः तेषु शब्देषु एकोऽपि एवं भूतः शब्दः नास्ति यस्य शब्दस्य संस्कारः व्याकरणेन न भवति। यथा गावी इति ङीप प्रत्ययान्तः शब्दः अथ च गोदोहन पात्र विशेषार्थकः। गावी गोणी अपि शब्दः तथा भूतः एव। एवमेव गोता शब्दस्य तु तस्य भावस्त्वतलौ इति सूत्रस्य यदा व्याख्यानं भगवता भाष्यकारेण कृतं तलप्रत्ययस्य च उदाहरणं दत्तं तदा कंठरवेण उक्तं गोरभावः गोता। एवमेव गोपतलिका शब्दस्यापि साधुत्वं भवति। गोपतलिका शब्देपि व्याकरणेन संस्कारः भवति। चिन्तयन्तु यद् एषां शब्दानाम् अपशब्देषु परिगणनं कृतं तेषु समेषु शब्देषु व्याकरणेन संस्कारः भवति। अतः एषु शब्देषु स्वरूपतः असाधुत्वं न तिष्ठति। एषु शब्देषु स्वरूपतः असाधुत्वं न तिष्ठति। किन्तु अत्र अर्थभेदकृतः यदसाधुत्वं या अर्थभेदकृतं यत् असाधुत्वं तदसाधुत्वम् अस्ति। स्वरूपतः असाधुत्वं नास्ति एतेषु शब्देषु, किन्तु अर्थभेदकृतः यदसाधुत्वम् अस्ति तदसाधुत्वं वर्तते एषु शब्देषु। एवं रीत्या शब्दानाम् असाधुत्वनिर्णयः द्विविधः भवति। एकः शब्दः स्वरूपतः असाधुः यस्य व्याकरणेन संस्कारः न जातः, यथा उदाहरणं दत्तं मया आणवेति वट्टयति इति। द्वितीयः शब्दः साधु भवति यद्यपि तस्य शब्दस्य व्याकरणेन संस्कारः जातः, किन्तु व्याकरणेन संस्कार जातेपि अर्थभेदकृतं यत् असाधुत्वं तद् असाधुत्वम् अस्ति। यदा गोणी शब्दस्य गोदोहन पात्रादि रूपे अर्थे प्रयोगः क्रियते तदा सः शब्दः साधु स्वार्थे साधु। स्वार्थे अर्थात गोणी शब्दजन्यः यः गोदोहन पात्रादि रूपः अर्थः तस्मिन् अर्थे गोणी शब्दः साधुः। तद भिन्न अर्थे असाधु, किंतु शासनादिमान पिंडरूपार्थे यदा गोशब्दस्य प्रयोगः क्रियते तदा सः एव गोणी शब्दः असाधुः। एवं रीत्या गोणी शब्दे यदसाधुत्वमस्ति तत्तु असाधुत्वम् अर्थभेदकृतम् असाधुत्वमस्ति। अयं विषयः बहुधा सूत्रेषु आगतः। यथा वार्तिकमस्ति वर्णकातान्तवे। वर्णकातान्तवे इत्यस्य तन्तूनां समूहः तो तन्तूनां समूहः इत्यर्थे यदा वर्णक शब्दस्य प्रयोगः क्रियते तदा वर्णका इति भवति। यदि पक्षी अर्थे प्रयोगः क्रियते चेत् वर्णिका इति भवति। अर्थात वर्णका अथवा वर्णिका उभयोः शब्दयोः स्वरूपतः असाधुत्वं नास्ति। एवमेव तारका ज्योतिषि। ज्योतिः नक्षत्रं। नक्षत्रे रूपे अर्थे यदा
शब्दः प्रयुक्तः भवति तदा तारका, तद्भिन्ने अर्थे यदा प्रयुक्तः भवति तदा तारिका। एतेन किम् आगच्छति? यद् तारका अथ च तारिका एतयोः शब्दयोः स्वरूपतः असाधुत्वं नास्ति। व्याकरणेन एतयोः शब्दयोः संस्कारः भवति, संस्कारः जातः। तथापि यः यस्मिन् अर्थे यस्य शब्दस्य शक्तिः या यस्य शब्दस्य यः अर्थः निर्धारितः तद्भिन्ने अर्थे यदि शब्दस्य प्रयोगः क्रियते चेत् तदा तस्यैव शब्दस्य असाधुत्वं भवति। अतएव मया उक्तं यद् अर्थभेदकृतमपि असाधुत्वं भवति। एवं रीत्या असाधोः निर्णयः, असाधु शब्दानां निर्णयः कर्तव्यः। तो अर्थप्रत्यायना भेदे विपरीतस्तु असाधवः, अर्थात येषु शब्देषु शिष्टप्रयुक्तत्वं नास्ति अथवा व्याकरणेन संस्कारः नास्ति चेत् एवं भूतः ये शब्दाः भवन्ति ते शब्दाः असाधवः। असाधु ये शब्दाः स्वरूपतः ये असाधु शब्दाः। अत्र असाधु पदेन स्वरूपतः यः शब्दः असाधुः तस्यैव ग्रहणम्। तो स्वरूपतः यः शब्दः असाधुः तेन असाधु शब्देन अर्थबोधः तु भवति, किन्तु पुण्यजनकता नास्ति, अदृष्टोत्पादकता नास्ति। इदमेव तात्पर्यम् अस्याः कारिकायाः। अथ च यदि निष्कर्षः उच्यते अस्याः कारिकायाः तदा एवं भूतं निष्कर्षं वक्तुं शक्नुमः यद् अर्थबोध अन्यथानुपपत्या। यतोहि कारणमिदमस्ति यद् दर्शनान्तरे अर्थात नैयायिकादयः ये आचार्याः ये दार्शनिकाः सन्ति ते साधु शब्दे एव अर्थबोधजनकता स्वीकुर्वन्ति। असाधु शब्दे तन्मते असाधु शब्दे अर्थप्रत्यायकता नास्ति। यदि असाधु शब्दे अर्थप्रत्यायकता नास्ति चेत् तदा ये अशिक्षिताः पामराः येषां जनानां साधु शब्दानां ज्ञानमेव नास्ति तेषां जनानां कथम् अर्थबोधः? तदा तेषां सिद्धान्तः विस्तृतः सः सिद्धान्तः अद्य नैव तस्य उपस्थापनं करिष्यामि, किन्तु तेषां निष्कर्षेण यः सिद्धान्तः तम् एव कथयामि यद् कारणद्वयं प्रतिपादितं तैः यद् असाधु शब्दं श्रुत्वा साधु शब्दस्य स्मरणं भवति। अतः स्मरणात् बोधः अथवा भ्रमात् बोधः, तत्र कारणद्वयं प्रतिपादितम्। एकं कारणं स्मरणं, द्वितीयं च कारणं भ्रमः। अतः भ्रमात् बोधः अथवा स्मरणात् बोधः। स्मरणं संभवति न वा? असाधु शब्देन साधु शब्दस्य स्मरणं संभवति वा? असाधु शब्दे साधु शब्दस्य भ्रमः संभवति न वा इति विचारणीयः विषयः आगमिष्यति। अयं विषयः अग्रे ब्रह्मकाण्डस्य समाप्तौ अयं विषयः आगमिष्यति। षट्कारिकायाम् अयं विषयः प्रतिपादितः, षट्कारिकासु अयं विषयः प्रतिपादितः वर्तते। षट्सु कारिकासु अयं विषयः प्रतिपादितः वर्तते। अतः यदा आगमिष्यन्ति ताः कारिकाः तदा अस्य विषयस्य उपस्थापनमहं करिष्यामि। एवं तर्हि एवं रीत्या साधु शब्देभ्यः एव साधु शब्दः एव प्रयोक्तव्यः, न साधु शब्दः इत्येव इदं अयं विषयः अस्यां कारिकायां प्रतिपादितमस्ति। अथ च साधुत्वस्य ज्ञानं कया रीत्या कर्तव्यम् इदमपि अस्यां कारिकायां प्रतिपादितम्।
इत्येव उक्त्वा अद्यहं विरमामि। धन्यवादाः। पुनः श्वः भगवत कृपया पाठनाय ब्रह्मकाण्डं पाठनाय उपस्थितो भविष्यामि यथा समयं। तावत् कृते भवतां समेषां कृते धन्यवादाः। नमो नमः।